आगतवन्तः, अतः भाषास्तरः विभिन्नः अस्ति। वस्तुतः अस्माकं महान् लाभः अद्य कक्षायां न भवति, यतः स्तरभेदः महान् अस्ति। किञ्चित् संस्कृतवातावरणं, किञ्चित् चर्चा, तदर्थम् आरम्भे अहं किञ्चित् पाठयामि। कदाचित् सरलं भवेत्, कदाचित् कठिनमपि भवेत्, यतः स्तरभेदः अस्ति। समानस्तरः अपि अस्ति, पाठः वेगेन गच्छति, सम्यक् भवितुम् अर्हति। अहं न जानामि स्तरभेदः अस्ति, अपि च मम परिचयोपि नास्ति बहूनाम्, अतः स्तरज्ञानं मम नास्ति। अतः अहम् एकस्मिन् स्तरे किञ्चित् पाठयामि। एषा पाठः एव इति न, किञ्चित् व्याकरणस्य चर्चा, किञ्चित् सुगन्धस्य आस्वादनम्। यदि मध्ये प्रश्नाः सन्ति तर्हि यदा कदापि प्रष्टुं शक्नुवन्ति। कक्षायां सर्वदा भवति अन्ते प्रष्टव्यम् अथवा एवं करणीयम् अन्ते इष्टास्तु इति वदति, तथा औपचारिकता कापि नास्ति। यदि विषयः उक्तः अस्ति न ज्ञातः तर्हि पुनः प्रष्टुं शक्नुवन्ति, यदा कदापि मध्ये प्रष्टुं शक्नुवन्ति। अहं संस्कृतेन वदामि, भवतां प्रश्नः संस्कृतेन चेत् सन्तोषः, आङ्ग्लभाषा, कन्नडभाषा, या कापि भाषा भवितुं वदति, प्रश्नस्य नियमः नास्ति। मम पाठः संस्कृतेन, विषयः कः भवतु इति तान् पृष्टवान्, तेषामपि बहु स्पष्टता इति नास्ति। यतः स्तरभेदः महान् अस्ति इति कारणतः, तर्हि किञ्चित् विभक्तिविषये वयं चर्चां कुर्मः। अयमेव विषयः इति नास्ति, यथा गच्छति तथा एषा कथा इव, आरम्भः इतः भवति, अनन्तरम् अनुवर्तनं येन केनापि क्रमेण भवितुम् अर्हति। विभक्तिविषये वयं किं किं जानीमः, कति विभक्तयः सन्ति? सप्त विभक्तयः सन्ति। विभक्तयः किं कुर्वन्ति, तासाम् आवश्यकता का? क्रियापद सर्वदवाक्ये क्रियापदं मुख्यं भवति, सर्ववाक्येषु, तत् संस्कृते न अन्यभाषासुपि मुख्यं किं क्रियापदं, यथा रेल् भवति, तत्र मुख्यं किं भवति? इञ्जिन् नाम यन्त्रं, यन्त्रेण सह अन्यः सर्वाणि सम्बन्धानि भवन्ति, तथा वाक्ये मुख्यं भवति क्रियापदम्। क्रियापदस्य अन्य शब्दस्य सम्बन्धः भवेत्, तथा इञ्जिन् भवति, बोगी भवति, तस्य एक लिङ्क् निमित्तं किमपि व्यवस्था भवति, एवं किमपि कर्तुं व्यवस्था भवति, तथा विभक्ति कार्यं करोति। रामः गृहं गच्छति इति वाक्यमस्ति, क्रियापदं किं? गच्छति इति। तर्हि रामशब्दस्य क्रियापदस्य च एकः सम्बन्धः अस्ति, सम्रिलेशन् अस्ति, तत् रामः इति प्रथमा विभक्तिः दर्शयति अत्र। गृहम् इत्यत्र का विभक्तिरस्ति? द्वितीया विभक्तिरस्ति। सा किं करोति? गृहशब्दस्य क्रियापदस्य च एकः सम्बन्धः अस्ति, सः कः इति दर्शयति। एवञ्च विभक्तीनां कार्यं किम्? क्रियापदस्य शब्दस्य च सम्बन्धः, तत्र लेशन् भवति, तत् दर्शयति। सः सम्बन्धः विभक्तिता पूर्वतोपि एकः कारकम् इति एकः शब्दः अस्ति, सः सम्बन्धं सूचयति, सम्बन्धस्य विभक्तिः भवति। कारकस्य विभक्तेश्च बहु भेदः इति वक्तुं न शक्यते। विभक्तिम् अयं पश्यामः, सप्तविभक्तयः सन्ति, अनन्तरम् एका सम्बोधना विभक्तिः इति अस्ति, तत्र प्रथमाविभक्तेः एव एकः भागः अष्टमः इति वक्तुं शक्नुमः। सप्तविभक्तयः सन्ति अथवा अष्टमी इति अस्ति इति वक्तुं शक्नुमः। अत्र विभक्तिरूपाणि संस्कृतभाषायां कठिनानि भवन्ति। किमर्थं? लिङ्गभेदात् रूपाणि विद्यन्ते, अनन्तरम् अन्तर्भेदादपि, अकारान्तस्य षष्ठी वक्तुं शक्नुमः। रामः रामस्य, हरिः हरिस्य इति न भवति, गुरुः गुरुस्य इति न भवति, एवं परिषद् इति अस्ति, परिषदस्य इति न भवति। एवं भेदाः किमर्थं भवन्ति? अन्तकारणतः, एवञ्च अन्तकारणतः लिङ्गकारणतः च रूपाणि भिन्नानि भिन्नानि भवन्ति। रामः रामस्य, रमा रमायाः इति वक्तव्यं, लिङ्गकारणतः भेदः। एवं विभक्तिरूपाणि अन्तकारणतः अनन्तरं लिङ्गकारणं
विद्यन्ते। अतः एव संस्कृतभाषायां वैहत्व अन्यासु भाषासु एषा क्लेशः नास्ति। भवतां मातृभाषा कन्नड तेलुगु तमिळु तत् सर्वत्रापि एवं विभक्ति कण्ठस्थीकरणं नास्ति। एकं तु श्रवणमस्ति, आबाल्यात् वयं बहु शृणुमः मातृभाषा जन्मना शृणुमः, श्रवणसंस्कारकारणतः एकं कारणं। द्वितीयं सा व्यवस्था सरला अस्ति, तत्र अन्तर्व्यवस्था लिङ्गव्यवस्था अपि अस्ति किन्तु बहु कठिना नास्ति। अतः मातृभाषायां वयं रूपाणां कण्ठस्थीकरणं न कुर्मः, किन्तु संस्कृतभाषायां तत् अनिवार्यं भवति। अतः भवन्तः विद्यालयं प्रति गच्छन्ति इदानीम् अत्र भवन्तः कक्षां गच्छन्ति, अध्यापकः बहु कण्ठस्थं करोतु इति न वदेत्, किन्तु यदा विद्यालयं गच्छन्ति तत्र आदौ किं वदन्ति अध्यापकाः, रामशब्दः हरिशब्दः गुरुशब्दः एवं कण्ठस्थं करोतु इति वदन्ति। आधुनिकविद्यालये कदाचित् इदानीं समयः अधुना भवति, किन्तु पारम्परिकविद्यालयाः भवन्ति, ट्रेडिशनल् अध्ययनं यत्र भवति तत्र एकं वर्षं यावत् प्रायः एतदेव करणीयं भवति। रामः एतेषां सर्वेषां रूपाणि शब्दरूपावली इति एक पुस्तक एकं पुस्तकमस्ति, तत् समग्रम् आदौ वक्तव्यं, धातुरूपावली इति भवति, गच्छति गच्छत् आगच्छन्ति इति सर्वाणि रूपाणि वक्तव्यानि। एतानि सर्वाणि यदा कण्ठस्थानि भवन्ति अनन्तरमेव पाठस्य आरम्भः भवति। एकं वर्षं यावत् कण्ठस्थं कारयन्ति प्रायः समग्रशब्दरूपावली समग्रधातुरूपावली च यदि बुद्धौ तिष्ठति अनन्तरं पाठस्य आरम्भः भवति। एवं कण्ठस्थीकरणीयं भवति विशिष्य विभक्तिनिमित्तं, रूपभेदः महान् अस्ति। वयं समग्रं न पश्यामः इदानीं, केवलं कस्मिन् कस्मिन् अर्थे अथ कस्मिन् प्रसङ्गे का का विभक्तिः प्रयोक्तव्या इति क्रमेण एकैकं पश्यामः। आदौ द्वितीया विभक्तिं पश्यामः, द्वितीया विभक्तिः कुत्र प्रयुज्यते, बालकः ग्रन्थं पठति, एवं कर्म यत्र भवति तत्र द्वितीया विभक्तिं भवति सामान्यतया जानीमः। किन्तु अन्यः प्रश्नः, कर्मशब्दः कुत्र कुत्र प्रयुज्यते, यथा इदानीं गच्छति एतत् वर्तमानकाले भूतकाले एवं दशलकाराः ये सन्ति तत् सर्वत्रापि एवं रामः ग्रन्थं पठति, रामः ग्रन्थं पठतु, रामः ग्रन्थम् अपठतु, रामः ग्रन्थं पठेत् एवं सर्वत्रापि कर्मशब्दस्य प्रयोगः भवति। अनन्तरं त्वा यत्र भवति ततः पूर्वमपि कर्मशब्दस्य प्रयोगः भवति, यदा रामः ग्रन्थं पठित्वा पठति इत्यस्य एकं रूपं, पठति पठित्वा बहु भेदः नास्ति, किन्तु पठति ततः एव उत्पन्नम्, अतः ग्रन्थं पठित्वा विद्यालये गच्छति, त्वा इत्यतः पूर्वं भवति, तु इत्यतः पूर्वमपि भवति, रामः ग्रन्थं पठितुं विद्यालये गच्छति तत्र भवति, तर्हि आदौ गच्छति अगच्छत् गच्छेत् एतेषः रूपेषु तत्र क्रियापदम् इति वयं सद्यकाले चिन्तुमः, ततः पूर्वं कर्मफलं भवति। अनन्तरं त्वा तस्य विस्तारः त्वातः पूर्वमपि कर्मफलं भवति, तुमन्तः पूर्वं कर्मफलं भवति, एतद् इत्यन्यत् कुत्रापि भवति वा, इतोपि एकमस्ति पठन् इति पुस्तकम् इदमस्ति, ग्रन्थं पठन् निद्रा अथवा किमपि सङ्गीतं शृणोति तत्र ततः पूर्वमपि कर्मफलं भवति। एवं कर्मफलम् एतेषु स्थलेषु प्राधान्येन गच्छति अगच्छति इत्यादि क्रियापदतः पूर्वं, त्वा प्रत्ययता पूर्वं भवितुमर्हति, तुमन् प्रत्ययता पूर्वं भवितुमर्हति, अनन्तरं गच्छ गच्छन् पठन् तद् शत्रु इति प्रत्ययः इति उच्यते ततः पूर्वम् एतेषु स्थलेषु कर्मफलं भवितुमर्हति। प्रायः कर्मफलस्य कर्मफलस्य अभिज्ञानं करोतु, पठन्दोषादिभिः एकं क्रियापदमस्ति, सकर्मकः कर्मकः इति शब्दः श्रुतो वा, सकर्मकर्मकः यस्य कर्मफलं भवति सः अकर्मकः, अकर्मकः यस्य कर्मफलं नास्ति अकर्मकः, तस्य अभिज्ञानं करोतु, एकं क्रियापदमस्ति, सकर्मकर्तः अकर्मकर्तः इति कथं ज्ञातव्यं, यदि भवन्तः कथं जानन्तः सन्ति
तेन पठति इति अस्ति, सः सकर्मको वा कर्मको वा पठति अथवा उपविशति उत्तिष्ठति, तेन सर्वे सकर्मका वा अकर्मका वा कथं ज्ञातम्? प्रश्नं करोति किम् इति प्रश्नः करणीयः, यदि उत्तरमस्ति सकर्मकं, यदि उत्तरं नास्ति अकर्मकं, सर्वे अङ्गीकुर्वन्ति वा? सम्मध्ये पठति इति अस्ति, किं पठति? पुस्तकं पठति, उत्तरम् अस्ति अतः सकर्मकम्। इदानीम् उपविशति इति अस्ति, किम् उपविशति? कुत्र इत्यस्य उत्तरमस्ति, किन्तु किम् इत्यस्य उत्तरं नास्ति अतः अकर्मकम्। सामान्य भवति अन्यदेकं क्रिया भवति खलु, इदानीं विकसति इति सूत्रम् उद्घाटनीयं खलु। उत्तरं नास्ति
दीर्घायु आवली अस्ति एतान् सर्वान् अंशान् वयं जानीमः अनेक किञ्चित् तादृशवाक्ये अधिकतया न वदामः धिक् इति एकः शब्दः अस्ति तस्य योगे द्वितीया करणीया प्रायः प्रादेशिकभाषासु धिक् योगे चतुर्थी भवति तर्हि तस्मै धिक्कारः इति वयं सामान्यतया वदामः यदा विरोधः करणीयः भवति एवम् एतस्मै धिक्कारः एतस्मै धिक्कारः इति इत्येव प्रादेशिकभाषायां भवति किन्तु संस्कृतभाषायां किं भवति तं धिक् मुख्यमन्त्री अस्ति सः भ्रष्टः अस्ति वयं तस्य धिक्कारं वक्तुम् इच्छामः तर्हि मुख्यमन्त्रिणं धिक् व्याकरणं बहु कठिनमस्ति अस्माभिः न रोचते व्याकरणं धिक् तस्य योगे द्वितीया किन्तु प्रायः चतुर्थी अन्यासु भाषासु अपि नास्ति द्वितीया एव अन्यासु भाषासु चतुर्थी श्रूयते तस्य कारणेन कदाचित् द्वितीयां वदेम चतुर्थीं वदेम तत् दोषः एव किन्तु गच्छति इत्यत्र द्वितीया चतुर्थी वेदापि अस्ति रामः विद्यालयं गच्छति रामः विद्यालयाय गच्छति अस्माकं मातृभाषायां विद्यालयाय गच्छति इति अस्ति तत् साधुः संस्कृतभाषायां अपि विद्यालयं गच्छति अथवा विद्यालयाय गच्छति तत् आप्षन् द्वयमस्ति किन्तु धिक् योगे एकमेव आप्षन् आप्षन् द्वये न चतुर्थी तृतीया इति नास्ति अतः हा मुख्यमन्त्रिणं धिक् तं धिक् तस्मै धिक् इति क्रमः न तदा प्रति इत्यस्य योगे द्वितीया भवति एषः प्रति इति शब्दः कामधेनु एव अस्माकं बहुधा उपकारं भवति आम् इदानीं अन्यप्रसङ्गः किञ्चित् भिन्नप्रसङ्गः अनन्तरं षष्ठीप्रसङ्गे तस्य उपयोगं करोमि प्रति इति बहुधा अस्माकम् उपकारं करोति तदा प्रतियोगे अपि द्वितीया भवति एवं द्वितीया भवति एतेषु प्रसङ्गे सामान्यतः कर्मपदं यत्र भवति तत्र कर्मपदं कुत्र कुत्र भवति इति दृष्टवन्तः परितः अभितः उभयतः इत्यादिना शब्दानां योगे द्वितीया भवति अनन्तरं धिक् इत्यस्य शब्दस्य योगे द्वितीया भवति प्रति इत्यस्य योगे द्वितीया भवति एतावन्तं द्वितीयाया प्रसङ्गः हा विना योगे अपि द्वितीया भवति विना योगे केवलं द्वितीया न पञ्चमी अपि विना योगे विभक्तित्रयम् आप्षन् त्रयमस्ति अत्र रामं विना रामेण विना रामात् विना इति क्रियापदेन सह सम्बन्धः यत्र अस्ति तत्रैव अधि तिष्ठति अधिवसति अधिशेते तादृशद्वितीया भवति तत्तु बहु विरलं लोके वयम् अधितिष्ठति कदाचित् वदामः तथा इदानीम् अधिगच्छति अधिगच्छति इत्यस्य गच्छति इत्येव तिष्ठति इति वस्तुतः अकर्मकधातु सः अधितिष्ठति इति सः सकर्मकत्वं प्राप्नोति सिंहासनं हा सिंहासनम् अधितिष्ठति अहम् एषः प्रदेशः कः इन्द्रानगरं वा अहम् इन्द्रानगरम् अधिवसामि इन्द्रानगरे नास्ति इन्द्रानगरम् अधिवसामि अधितिष्ठामि अहं प्रकोष्ठम् अधिशये तत्र शयनं करोमि इत्यर्थः प्रकोष्ठे शये शयनं करोमि किन्तु अहं प्रकोष्ठम् अधिशये इति शक्यते अधितिष्ठति अधिवसति अधिशेते एवं त्रयाणां योगे अधि इति योगे द्वितीया भवति किन्तु विरळं किन्तु कदाचित् किञ्चित्